नमस्ते पुनः स्वागतम् अस्मिन् कौटिल्यस्य परिप्रेक्ष्ये भारतीय अर्थशास्त्रम् इति पाठे। अस्मिन् पाठे वयम् अर्थशास्त्रसम्बद्धाः ग्रन्थाः के इत्यस्मिन् विषये ज्ञानं प्राप्नुमः। अर्थशास्त्रम् इत्येतत् महच्छत्रं बहवः बहुधा चिन्तयन्ति। यदा अर्थशास्त्रम् इति शब्दस्य प्रयोगः क्रियते अर्थशास्त्रम् इति यत् कौटिल्येन यः ग्रन्थः रचितः तस्य नाम अर्थशास्त्रम् इति। अन्यत् अर्थशास्त्रशब्दस्य प्रायः लोकभाषाप्रभावतः एकोनॉमिक्स् इत्यर्थे प्रयोगः दृश्यते। तो अर्थशास्त्रम् इति यदस्ति तत् एकस्य ग्रन्थस्य नाम न। अर्थशास्त्रम् इति महान् कश्चन समुद्रः, यस्मिन् समुद्रे यत् समुद्रं प्रतिपादयितुं बहवः ग्रन्थाः तत्र आविर्भूवन्। बहुभिः आचार्यैः ग्रन्थाः विरचिताः, विचाराः उपस्थापिताः। एवञ्च तत्र केषु ग्रन्थेषु अर्थशास्त्रविचाराः उपलभ्यन्ते इति विषये अस्मिन् पाठे वयं प्रयत्नं करिष्यामः। एवञ्च राजनीतिसम्बद्धाः ग्रन्थाः के, अर्थात् अर्थशास्त्रसम्बद्धाः ग्रन्थाः के, कुत्र अर्थशास्त्रविचाराः उपलभ्यन्ते इति चेत् धर्मशास्त्रग्रन्थेषु उपलभ्यते। यथा मनुस्मृतिः, याज्ञवल्क्यस्मृतिः, एतेषु ग्रन्थेषु इदानीं मनुस्मृतिं यदि गृह्णीमः तत्र आचारव्यवस्था, व्यवहारव्यवस्था, राजधर्मप्रकरणम् इत्येवं प्रकरणानि विद्यन्ते। सर्वाण्यपि इमानि प्रकरणानि राजनीतिसम्बद्धान्येव। कदाचित् साक्षात् राजनीतिं बोधयन्ति, कदाचित् मार्गान्तरेण वा राजनीतिं प्रति साहाय्यमाचरन्ति इति मनुस्मृतिविषये, याज्ञवल्क्यस्मृतिविषये। एतेषु स्मृतिग्रन्थेषु, धर्मशास्त्रग्रन्थेषु राजनीतिविचाराः, अर्थशास्त्रविचाराः उपलभ्यन्ते। अन्यत् अर्थशास्त्रमेव प्रधानीकृत्य कृताः केचन ग्रन्थाः सन्ति, यथा कौटिलीयम् अर्थशास्त्रम्। अत्र कौटिलीय अर्थशास्त्रे अर्थशास्त्रमिति नामपदम्, अन्यत्र अर्थशास्त्रमिति शास्त्रस्य संज्ञा, शास्त्रसंज्ञा, अत्र ग्रन्थसंज्ञा। एतयोः अस्ति भेदः। अर्थात् अर्थशास्त्रम् इति उच्यमाने केवलं कौटिल्येन विरचितमेव अर्थशास्त्रम्, अन्यत् सर्वं न इति न। कौटिलीयस्य अर्थशास्त्रस्य अर्थशास्त्रमिति ग्रन्थस्य संज्ञा, अन्यत्र सर्वत्र अर्थशास्त्रमिति तत्र शास्त्रसंज्ञा, अर्थः इति। तत्र कौटिल्यः स्वयमेव ब्रवीति, पृथिव्याः लाभे पालने च यावन्त्यर्थशास्त्राणि पूर्वाचार्यैः प्रस्थापितानि तानि सर्वाणि संहृत्य एकमिदमर्थशास्त्रं कृतम् इति। अर्थात् पूर्वैः आचार्यैः यानि अर्थशास्त्राणि प्रणीतानि इत्युक्ते अनेनैव ज्ञायते अर्थशास्त्रं नाम एकः ग्रन्थः न। बहुभिः आचार्यैः बहवः अर्थशास्त्रग्रन्थाः विरचिताः इति। इदानीम् अर्थशास्त्रग्रन्थेषु अन्यानि कौटिल्य अर्थशास्त्रम् इत्यन्यतमम्। नीतिशास्त्रम् इति प्रसिद्धानि यानि पुस्तकानि सन्ति तानि पुस्तकान्यपि अर्थशास्त्रबोधकान्येव। कदाचित् कथामार्गेण, कदाचित् सूत्रमार्गेण, कदाचित् श्लोकमार्गेण वा प्रतिपादितानि। तेषां ग्रन्थानां नामानि वयम् अग्रे द्रक्ष्यामः। एते प्राधान्येन अर्थशास्त्रबोधकानि पुस्तकानि अथवा अर्थशास्त्रबोधकाः ग्रन्थाः। एतदतिरिच्यापि प्रमुखाः केचन ग्रन्थाः सन्ति, यथा वेदाः, इतिहासाः, पुराणानि। एतेषु अपि अर्थशास्त्रविचाराः बहवः दृश्यन्ते। कदाचित् कथामूलकेन अर्थशास्त्रं बोधयन्ति, कदाचित् सूत्राणि अस्माभिः कौटिल्य अर्थशास्त्रे दृश्यन्ते, उदाहरणानि कदाचित् पुराणेषु लभ्यन्ते। इत्थम् अर्थशास्त्रम् इति यः विचारः अस्ति सः विचारः एकस्मिन् ग्रन्थे उपनिबद्धः नास्ति। शास्त्रमित्येव एकस्मिन् ग्रन्थे उपनिबद्धुं न शक्नुमः। शास्त्रमित्येतत् सर्वत्र व्याप्तम् अस्ति। हितशासकं यद्यद्भवति तत्सर्वं शास्त्रम्।
एकप्रयोजनोपनिबद्ध शेषार्थप्रतिपादकं यद्यदस्ति तत्सर्वं शास्त्रं तद् ग्रन्थे अस्तु वा न वा, पुनः निवृत्तिं प्रवृत्तिं च यद्बोधयति ततोपि शास्त्रं तद् ग्रन्थे अस्ति वा न वा। एवं च शास्त्रमित्येतत् ग्रन्थे एव भवेत् इति नास्ति। ग्रन्थातिरिच्यमपि एतानि लक्षणानि यदि तत्र सन्ति तर्हि तत् शास्त्रमेव। एवं च अर्थशास्त्रविषये बहवः ग्रन्थाः लभ्यन्ते। कैः ते ग्रन्थाः रचिताः चेत् आदौ यथा मया एकं वाक्यम् उक्तं कौटिल्यस्य अर्थशास्त्रे विद्यमानं पृथिव्याः लाभे पालने च यावन्त्यर्थशास्त्राणि पूर्वाचार्यैः प्रस्थापितानि तानि सर्वाणि संहृत्य एकमिदम् अर्थशास्त्रं। के ते पूर्वाचार्याः इति चेत् पूर्वाचार्याणां नामानि तत्र कौटिल्य अर्थशास्त्रे एव दृश्यन्ते। अनेन इदमपि अवगम्यते कौटिल्यः अतीव विनीतः आसीत्। बहवः कथयन्ति कौटिल्यः क्रूरस्वभाववान् आसीत्, कौटिल्यः मानी आसीत्, एवं सर्वं बहुधा कथयन्ति। परन्तु कौटिल्यस्य वाक्यानि यदि वयं पठामः अर्थशास्त्रे विद्यमानानि, तानि वाक्यानि दृष्ट्वा वयम् अवगच्छामः तादृशः विनीतः कश्चिदपरः न स्यादिति। नूनं भगवानेव स कौटिल्यः, नास्ति तत्र सन्देहलेशोऽपि। यतोहि कस्तावत् पूर्वेषाम् आचार्याणां नामानि वदेत्। स्वयं कदाचित् सः स्वयं लिखति चेदपि कोऽपि अवगन्तुं न शक्नोति एतत् कस्य वचनम् इति। परन्तु सः स्पष्टं लिखति एतद् मदीयं न, पूर्वाचार्यैः प्रस्थापितानि यानि अर्थशास्त्राणि तानि संगृह्य इदम् अर्थशास्त्रं कृतम् इति ब्रवीति। के ते पूर्वाचार्याः इति पश्यामः। शुक्रः, बृहस्पतिः, विशालाक्षः, पिशुनः। पिशुनः नाम नारदः, नारदस्य अपरं नाम पिशुनः इति। वातव्याधिः, वातव्याधिः नाम उद्धवः, कृष्णस्य मन्त्री आसीत् खलु सः वातव्याधिः, तस्य अपरं नाम वातव्याधिः इति। भरद्वाजः, पराशरः, कौणपदन्तः, कौणपदन्तः नाम भीष्मः। कुणपस्य दन्तैव दन्तः यस्य सः इति विग्रहे तत् पितुः नाम आयाति। कुणपः नाम सर्पः, सर्पस्य दन्तैव यस्य दन्तद्वयम् अग्रे आसीत् तादृशः कश्चित् इति कौणपदन्तः। बहुदन्ती पुत्रः, बहुदन्ती नाम इन्द्रस्य मातुः नाम बहुदन्ती इति आसीत्, तत्पुत्रः इन्द्रः, बहुदन्ती पुत्रः नाम इन्द्रः। औशनस् नाम शुक्राचार्यस्य ये शिष्याः सन्ति ते औशनसः, तेषां शुक्रशिष्याः इत्यर्थः। एवं च एतेषां तत्र नामानि कौटिल्येन गृहीतानि सन्ति स्वकीये ग्रन्थे अर्थशास्त्रे। शुक्रस्य शुक्रनीतिः इति ग्रन्थः यद्यपि प्रसिद्धः, तत्र इतिहासकारैः उच्यते अद्य तत्र मतभेदाः सन्ति। केचन वदन्ति यः ग्रन्थः अधुना उपलभ्यते सः ग्रन्थः शुक्राचार्येण प्रणीतः नास्ति, तत्र कालान्तरे कश्चित् शुक्रनाम्ना कश्चित् तं ग्रन्थं प्रकाशितवान् इति। परन्तु तस्मिन्नपि ग्रन्थे शुक्राचार्याणां विचाराः तु उपलभ्यन्ते इत्यत्र सन्देहः नास्ति। बहवः विचाराः महाभारतादिषु शुक्राचार्यनाम्ना प्रकाशिताः विचाराः अत्र उपलभ्यन्ते इति कृत्वा तत्र महान् भागस्तु शुक्राचार्यस्य इति अवगम्यते। बृहस्पति विरचितं बृहस्पतिसूत्रम् इति उपलभ्यते, बृहस्पतिसंहिता इति उपलभ्यते। अस्मिन्नपि विषये विप्रतिपत्तिस्तु अस्ति एव, परन्तु शुक्रनीतिर्वा भवतु, बृहस्पतिसूत्रं वा भवतु, बृहस्पतिसंहिता वा भवतु, एते ग्रन्थाः आदेया एव। अत्र विचारास्तु सन्ति, ते ग्राह्याः। विशालाक्षः नाम शिवः, अस्य कुत्र उपलभ्यते इति यदि पश्यामः तर्हि पृथक् कश्चित् स्वतन्त्रः ग्रन्थः इति अधुना न कोऽपि उपलभ्यते, परन्तु विशालाक्षस्य ये विचाराः सन्ति ते विचाराः महाभारतस्य अनुशासनपर्वणि उपलभ्यते उमामहेश्वरसंवादे। संवादसन्दर्भे उमा राजनीतिविषये प्रश्नान् करोति, महेश्वरः तद् उत्तरति। एवं च तत्र राजनीतिविचाराः बहवः उपलभ्यन्ते इति कृत्वा विशालाक्षस्य यदि अर्थशास्त्रं किञ्चित् पठनीयं चेत्
सद्यः उपलभ्यमानेषु महाभारते अनुशासनपर्वणि उमामहेश्वरसंवादः तत्र पठनीयः। ततः पिशुनः नारदस्यापि अर्थशास्त्रम् इति कश्चन ग्रन्थः न उपलभ्यते, परन्तु नारदसंहिता इति कश्चन ग्रन्थः अस्ति। पुनः महाभारते सभापर्वणि नारदः युधिष्ठिरं प्रति कांश्चन प्रश्नान् उपस्थापयति राजनीतिसम्बद्धान्। तत्र एकः सम्पूर्णः अध्यायः एव तदर्थं वर्तते। सः अध्यायः महाभारतस्य कच्चित् सर्गः इति उच्यते। यतोहि सर्वेपि प्रश्नाः अत्र कच्चित् इत्येव क्रियते महर्षिणा नारदेण। अतः नारदकृत अर्थशास्त्रम् अथवा नारदस्य के विचाराः अर्थशास्त्रविषये इति ज्ञातव्यं यदि, तर्हि नारदस्मृतिर्वा अथवा महाभारतस्य सभापर्वणि विद्यमान नारदयुधिष्ठिरसंवादः वा तत्र पठनीयः। ततः उद्धवस्य वातव्याधेः विशेषतः अर्थशास्त्रं नोपलभ्यते। कदाचित् केचन विचाराः यत्र कृष्णः उद्धवेन सह सम्भाषते भागवते, ते विचाराः ग्राह्याः इति भाति। भरद्वाजः, अयं कः भरद्वाजः इति इतोपि स्पष्टता नास्ति। यतोहि भरद्वाजशब्देन द्रोणः अपि वर्तते। कणिङ्कः भरद्वाजः इति कश्चित् गान्धारदेशात् समागतः कश्चित् अस्य धृतराष्ट्रस्य मन्त्री कश्चित् विद्यते, सोऽपि भरद्वाजः, कणिङ्कः भरद्वाजः इति। सौराष्ट्रदेशराजा कश्चित् आसीत्, तस्य गुरुः कश्चित् भरद्वाजः इति आसीत्। एवं च बहवः भरद्वाजाः दृश्यन्ते अर्थशास्त्रग्रन्थेपि महाभारते अपि। अयं कस्य भरद्वाजस्य विषये कं भरद्वाजम् उद्दिश्य अयं वदति अथवा कस्य भरद्वाजस्य विचारान् अयम् उपस्थापयति इति तु अधुना स्पष्टं नास्ति। तथापि कणिङ्कभरद्वाज इति यदि वयं गृह्णीमः, तर्हि महाभारतस्य आदिपर्वणि वारणावतप्रकरणात् प्राक् धृतराष्ट्रः कणिङ्कं भरद्वाजम् आहूय तस्य आशयान् पृच्छति। तदा अयं यान् आशयान् प्रकटयति, ते आशयाः आधुनिक रियलिसम् इति वदामः, तेन सह सम्यक् सङ्गच्छते। सः अतीव प्राक्टिकल् मनुष्यः आसीत्। सः वदति, यः अस्माकं राज्यम् आहर्तुम् अर्हति तादृशः शत्रुः न कदापि जीवेत्, तस्य हननम् अवश्यं तत्र विधातव्यम् इत्येतादृशान् विचारान् सः उपस्थापयति। बहून् कटून् विचारान् उपस्थापयति, क्रूरान् विचारान् सः प्रतिपादयति। अतः अतीव प्राक्टिकल् मनुष्यः सः। तादृशः कश्चित् भरद्वाजः तत्र अस्ति। अत्र चाणक्यस्य अर्थशास्त्रेपि पश्यामः यदि भरद्वाजस्य वाक्यानि तादृशान्येव दृश्यन्ते। एकम् उदाहरणं दर्शयामि। राजा स्वपुत्रात् आत्मानं रक्षेत्। आत्मरक्षणम् इति सम्बद्धे एकः अध्यायः तत्र वर्तते। तस्मिन् अध्याये भरद्वाजस्य मतम् उपस्थापयन् कौटिल्यः ब्रवीति, भरद्वाजः ब्रूते इति, यदा पुत्रः जन्म प्राप्नोति राज्ञः दर्शनात् प्राक् एव स पुत्रः हन्तव्यः। राज्ञः स्नेहप्राप्तेः प्राक् एव स पुत्रः हन्तव्यः। यतोहि कर्कटसधर्माणो पुत्राः ते यदा कदापि पितरं हन्युः। एतादृशान् क्रूरान् विचारान् उपस्थापयति भरद्वाजः। एवं पराशरस्मृतिः इति उपलभ्यते, तत्र राजनीतिविचाराः उपलभ्यन्ते। कौणपदन्त, भीष्मस्य तु विचारविषये शान्तिपर्व अनुशासनपर्व इति पर्वद्वयं भीष्मविचाराः तत्र उपलभ्यन्ते। भीष्मः अर्थशास्त्रं सम्पूर्णं तत्र बोधयति। बहुदन्तीपुत्रस्य तु एतावता मया तु नोपलब्धः, परन्तु प्रायः क्वचित् महाभारते क्वचित् यदा अर्जुनः तत्र इन्द्रं मेलितुं गतवान्, तदा कश्चन संवादः यदि स्यात् तर्हि सः संवादः गृहीतुं शक्यः, अथवा पुराणेषु कदाचित् स्यात्। शुक्रशिष्याः औशनस इति पृथक् किमर्थं गृह्यते? तत्र कारणमस्ति। शुक्रः धर्ममार्गावलम्बी आसीत्। सः आन्वीक्षिकी, त्रयी, वार्ता, दण्डनीति इति चतस्रः विद्याः आसन्। ताः चतस्रः विद्याः अपि अध्येतव्याः आसन् इति। परन्तु उशनशिष्याः केवलं दण्डनीतिरेकैव विद्या इति तत्र प्रतिपादयन्ति। अतः तेषां मतं किञ्चित्
भिन्नमस्ति। औशनसाः नाम के? असुराः, दैत्याः, दानवाः, ते सुरभिन्नाः। धर्मविषये तेषां तथा आसक्तिः नास्ति इति वयं महाभारतरामायणपुराणादीन् अस्तु एते आसन् पूर्वाचार्याः येषां मतमाश्रित्य कौटिल्यः स्वकीयमपि मतं किञ्चित् संयोज्य अर्थशास्त्रं रचयति। के ग्रन्थाः तत्र एतेषां विचारान् तत्र प्रतिपादयन्ति इति चेत् इदानीं विष्णुशर्मणः पञ्चतन्त्रमस्ति। पञ्चतन्त्रम् इति यः ग्रन्थः अस्ति प्रायः लोके बालानां ग्रन्थः इति प्रसिद्धिः, परन्तु नायं बालानां ग्रन्थः। अयं ग्रन्थः वस्तुतः त्रयः दुष्टाः दुर्मेधसः बालाः आसन् एकस्य राज्ञः, अमरसिंहनाम्नः राज्ञः। ते बोधनीयाः आसन्, यद्यपि योग्याः ते, परन्तु दुर्मेधसः आसन्। अतः तान् बोधयितुं विष्णुशर्मा नामकः कश्चित् आचार्यः कञ्चित् बोधनमार्गं कञ्चित् आविष्कृतवान्। सः बोधनमार्गः पञ्चतन्त्रम् इति। अस्मिन् पञ्चतन्त्रे राजतन्त्राण्येव सन्ति। बालानां ग्रन्थः नायम्। अयं राजनीतिबोधकं कश्चन नूतनः बोधनक्रमः, राजनीतिबोधकः कश्चन बोधनक्रमः एषः। ततः भोजराजस्य युक्तिकल्पतरुः इति कश्चन ग्रन्थः अस्ति, भोजराजेन रचितं। क्षेमेन्द्रस्य नीतिकल्पतरुः इति, कामन्दकस्य नीतिसारः इति 4थे शताब्दौ कदाचित् रचितं। कामन्दकः स्वयं वदति अहं चाणक्यस्य शिष्यः इति। यद्यपि चाणक्यात् प्रायः बहुभ्यः शतकेभ्यः अनन्तरं सः जन्म प्राप्तवान्, तथापि आत्मानं सः चाणक्यशिष्यं मनुते। नारायणभट्टस्य हितोपदेशः इति ग्रन्थः अस्ति। सोमदेवस्य नीतिवाक्यामृतमिति किञ्चित् अद्भुतं किञ्चित् पुस्तकम् अस्ति। सूत्राणां सङ्ग्रहः एव एषः। प्रायः 1500 सूत्राणि सन्ति अस्मिन् ग्रन्थे। चाणक्यः यदि अवगन्तव्यः, अर्थशास्त्रं यदि अवगन्तव्यं, तर्हि पञ्चतन्त्रं, हितोपदेशः, सोमदेवस्य नीतिवाक्यामृतम् अवश्यं पठनीयम् इति मे आशयः। ततः शुक्राचार्यस्य नीतिसूत्रम् इति अस्ति, नीलकण्ठस्य व्यवहारमयूखः इति अस्ति, राजनीतिमयूखः इति अस्ति, चण्डेश्वरस्य राजनीतिरत्नाकरः इति कश्चन ग्रन्थः अस्ति, रामायणे कच्चित् सर्गः, महाभारते शान्तिपर्वः, महाभारतस्य सभापर्वणि 3योऽध्यायः, महाभारते पुनः आदिपर्वणि केचन अध्यायाः यत्र कणिङ्कस्य विचाराः उपलभ्यन्ते, महाभारतस्य अनुशासनपर्व अस्ति, कलहणस्य राजतरङ्गिणी, शिवभारतमिति शिवराजस्य छत्रपतिमहाराजस्य शिवराजस्य विषये शिवराजस्य इतिहासः वर्तते, तत्रापि राजनीतिविचाराः उपलभ्यन्ते। छत्रपतिसम्भाजीमहाराजस्य बुधभूषणम् इति किञ्चित् पुस्तकमस्ति, एतत्तु प्योर् अर्थशास्त्रपुस्तकमस्ति। शिवभारतं राजतरङ्गिणी इतिहासग्रन्थाः, तत्र तेषां व्यवहारेण अस्माभिः ज्ञातव्यम् अर्थशास्त्रं कथमासीत् इति। परन्तु छत्रपतिसम्भाजीमहाराजस्य बुधभूषणम् इति ग्रन्थे यथा कामन्दकस्य नीतिसारः अस्ति, यथा कौटिल्यस्य अर्थशास्त्रमस्ति, तद्वत् बुधभूषणम् इत्यपि कश्चन ग्रन्थः 17 शताब्दौ रचितः। एवं सोमेश्वरस्य मानसोल्लासः इति कश्चन ग्रन्थः, भोजस्य युक्तकल्पतरुः अयं भागः मास्तु इत्येवं मया तु केषाञ्चन ग्रन्थानाम् उल्लेखः अत्र कृतः। अत्र बहवः ग्रन्थाः सन्ति ये अर्थशास्त्रस्य विचारान् प्रतिपादयन्ति, बोधयन्ति च। यथा पूर्वमुक्तम्, अर्थशास्त्रम् इति ग्रन्थः न, अयं कश्चन विचारः। सः विचारः यदि यः कोऽपि अर्थसम्बद्धः विचारः यः कोऽपि भवतु, यदि तत् हितशासकं भवति, एकप्रयोजनोपनिबद्ध अशेषार्थप्रतिपादकं भवति, लोक अनधिगतार्थज्ञापकत्वं तस्मिन्नस्ति, निवृत्तिं प्रवृत्तिं च बोधयति, तर्हि सः विचारः अवश्यं शास्त्रम् इति वक्तव्यम्। अनेन वयम् अर्थशास्त्रसम्बद्धाः ग्रन्थाः के अर्थशास्त्रकारात् चाणक्यात् पूर्वम् आचार्याः अभूवन्, एतादृशान् विचारान् वयम् अस्मिन् पाठे अधिगतवन्तः। धन्यवादः, नमस्कारः, पुनर्मिलामः।